उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम् नृसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम्। अस्मिन् कुम्भे ॐ नारसिंहमावाहयामि, तपोनाथमावाहयामि, महाफलमावाहयामि, महाविष्णुमावाहयामि, शङ्खं चक्रं च चापं वरसुवसुविषं शूलपाशाङ्कुशाग्निं बिभ्राणां पज्जकेटौ हलमुसलगदा कुन्दमद्युग्धदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलतलतनिभं हारकेयूरभूषं ध्यायेत् षट्कोणसंस्थं सकलरिपुजनः प्राणसंहारचक्रं बिन्दुत्रिकोणवसुकोणदशारयुग्मं पन्वश्रनाथतलसंयुतषोडशारम् वृद्धत्रयं च धरणीं सदनं च पश्चात् श्रीचक्रमेव परदेवताय भूमानन्दोऽग्रे भुवनस्य गोप्ता वामभ्य ईशं ह्यमरामराश्च कुर्वतेऽग्नौ सुकृतं कृतेन वन्ध्यो न एष पशुषूणि दद्यात् तथा तथा मामुप्रयागधीनां सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नश्चक्रः प्रचोदयात्। वायुरन्त।